दर्पणम् शुभा शुभ फलैरेवम् मोक्षसे कर्म बन्धनैः संन्यास योग युक्तात्मा विमुक्तो माम् उपैष्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु माम् भक्त्या मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारो भजते माम् अनन्यभाग् सादर एव च मन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा सस्वच्छान्तिं निगच्छति कौन्देय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य एपि स्योपापयोनयः स्त्रियो वैश्यास्तदा शूद्रास् तेऽपि यान्ति परां गतिम् किं पुनर्भ्रामणाः पुण्या भक्ता राजश्रयस्तदा नित्यम् असुखं लोकम् मम प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एवैष्यसि त्वैवम् आत्मानं मत्परायणाः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्यराजगुह्ययोगो नाम अदन्नवमोऽध्यायः।